श्री गणेशाय नमः। अथ श्री पद्मपुराणोक्त निरोगकारी आदित्य हृदय स्तोत्र। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यति तस्य, सर्वदुःखं च नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरति ध्रुवं, सर्वतीर्थकरं चैव, सर्वकामफलप्रदं, यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। सूर्यस्य द्वादश नाम नमस्कारम्। ओम आदित्याय नमः, ओम दिवाकराय नमः, ओम भास्कराय नमः, ओम प्रभाकराय नमः, ओम सहस्रांशवे नमः, ओम त्रिलोचनाय नमः, ओम हरिदस्वाय नमः, ओम विभावसवे नमः, ओम दिनकराय नमः, ओम द्वादशात्मकाय नमः, ओम त्रिमूर्तये नमः, ओम सूर्याय नमः। विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्रीकृष्ण ऋषिः अनुष्टोप्छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्, विन्यसेत् करयोः सूर्यं करणयोश्च दिवाकरं, नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्, पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्, सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं, बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्, वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे, हस्ता उष्णकरः पातु हृदयं पातु भानुमान्, स्तनभारं महातेजा आदित्यमुदरे न्यसेत्, पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले, कट्यां तु विन्यसेत् धंसं रुद्रमूर्वो विन्यसेत्, जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः, पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं, सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत्, बाह्यतस्तु तमोघ्नं भगमभ्यन्तरे न्यसेत्, एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः, ललाटे रवये नमः, करयोः सूर्याय नमः, कर्णयोः दिवाकराय नमः, नासिकायां भानवे नमः, मुखे भास्कराय नमः, ओष्ठयोः पर्जन्याय नमः, जिह्वायां तीक्ष्णाय नमः, कण्ठे सुवर्णरेतसे नमः, स्कन्धयोः तिग्मतेजसे नमः, बाहुवोः पूषणाय नमः, पृष्ठे मित्राय नमः, दक्षहस्ते वरुणाय नमः, वामहस्ते त्वष्टारं नमः, हस्तौ उष्णकराय नमः, हृदये भानुमते नमः, स्तनयोः महातेजसे नमः, उदरे आदित्याय नमः, पृष्ठे अर्घमणाय नमः, नाभौ विद्यादादित्याय नमः,
कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नोः गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघनंसाय नमः अभ्यन्तरे भगाय नमः ध्यान भास्वदरत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घ्यं दिवाकर मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशत्तूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषां पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। अथ श्री सूर्यमंडल स्तोत्र। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शंकरात्मने नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्याद्दिह मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां
यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। अथ श्री सूर्य कवच। श्री सूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयनद्वन्द्वम् आदित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यं अरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्री सूर्य देवार्पणमस्तु। आदित्य हृदय स्तोत्र। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु
षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। सूर्यस्य द्वादशनाम नमस्कारम्। ओम आदित्याय नमः, ओम दिवाकराय नमः, ओम भास्कराय नमः, ओम प्रभाकराय नमः, ओम सहस्रांशवे नमः, ओम त्रिलोचनाय नमः, ओम हरिदस्वाय नमः, ओम विभावसवे नमः, ओम दिनकराय नमः, ओम द्वादशात्मकाय नमः, ओम त्रिमूर्तये नमः, ओम सूर्याय नमः। विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्रीकृष्ण ऋषिः अनुष्टोप श्री सूर्य नारायणो देवता हरितहय रथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोग निवारणाय श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं करणयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कंठे स्कन्धयोस्तिग्मतेजसं बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासां मूर्ध्नि अर्काय नमः, ललाटे रवये नमः, करयोः सूर्याय नमः, कर्णयोः दिवाकराय नमः, नासिकायां भानवे नमः, मुखे भास्कराय नमः, ओष्ठयोः पर्जन्याय नमः, जिह्वायां तीक्ष्णाय नमः, कंठे सुवर्णरेतसे नमः, स्कन्धयोः तिग्मतेजसे नमः, बाहुवोः पूषणाय नमः, पृष्ठे मित्राय नमः, दक्षहस्ते वरुणाय नमः, वामहस्ते त्वष्टारं नमः, हस्तौ उष्णकराय नमः, हृदये भानुमते नमः, स्तनयोः महातेजसे नमः, उदरे आदित्याय नमः, पृष्ठे अर्घमणाय नमः, नाभौ विद्यादादित्याय नमः, कट्यां हंसाय नमः, ऊर्वोः रुद्राय नमः, जाह्नोः गोपतये नमः, जङ्घयोः सवित्रे नमः, पादयोः विवस्वते नमः, गुल्फयोः प्रभाकराय नमः, सर्वांगे सहस्रांशवे नमः, दिग्विदिक्षु भगाय नमः, बाह्ये तमोघनंसाय नमः, अभ्यन्तरे भगाय नमः,
ध्यानम् भास्वदरत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशत्तूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। अथ श्री सूर्यमंडल स्तोत्र। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शंकरात्मने नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्याद्दिह मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वगतस्य विष्णोः
आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। अथ श्री सूर्य कवच। श्री सूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकं सूर्यो व्यान्नयनद्वन्द्वम् आदित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यम् अरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्री सूर्य देवार्पणमस्तु। आदित्य हृदय स्तोत्रम्। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः
दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। सूर्यस्य 12 नाम नमस्कारम्। ओम आदित्याय नमः, ओम दिवाकराय नमः, ओम भास्कराय नमः, ओम प्रभाकराय नमः, ओम सहस्रांशवे नमः, ओम त्रिलोचनाय नमः, ओम हरिदश्वाय नमः, ओम विभावसवे नमः, ओम दिनकराय नमः, ओम द्वादशात्मकाय नमः, ओम त्रिमूर्तये नमः, ओम सूर्याय नमः। विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्रीकृष्ण ऋषिः अनुष्टोप श्री सूर्य नारायणो देवता हरितहय रथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोग निवारणाय श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं करणयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कंठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाहुवोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकराय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नोः गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघनंसाय नमः अभ्यन्तरे भगाय नमः ध्यानम् भास्वदरत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ
सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः। अग्निमीले नमस्तुभ्यम् ईशत्तूर्यस्वरूपिणे अज्ञायाहि वीतये त्वं नमस्ते ज्योतिषां सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीपनमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। अथ श्री सूर्यमंडल स्तोत्र। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शंकरात्मने नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्याद्दिह मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं
यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। अथ श्री सूर्य कवच। श्री सूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयनद्वन्द्वम् आदित्यः करणयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यम् अरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्री सूर्य देवार्पणमस्तु। आदित्य हृदय स्तोत्र। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च।
सूर्यस्य द्वादशनाम नमस्कारम्। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्रीकृष्ण ऋषिः अनुष्टोप्छन्दः श्री सूर्यनारायणो देवता हरितहय रथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानरजातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं करणयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः। ललाटे रवये नमः। करयोः सूर्याय नमः। कर्णयोः दिवाकराय नमः। नासिकायां भानवे नमः। मुखे भास्कराय नमः। ओष्ठयोः पर्जन्याय नमः। जिह्वायां तीक्ष्णाय नमः। कण्ठे सुवर्णरेतसे नमः। स्कन्धयोः तिग्मतेजसे नमः। बाहुवोः पूषणाय नमः। पृष्ठे मित्राय नमः। दक्षहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तौ उष्णकराय नमः। हृदये भानुमते नमः। स्तनयोः महातेजसे नमः। उदरे आदित्याय नमः। पृष्ठे अर्घमणाय नमः। नाभौ विद्यादादित्याय नमः। कट्यां हंसाय नमः। ऊर्वोः रुद्राय नमः। जाह्नोः गोपतये नमः। जङ्घयोः सवित्रे नमः। पादयोः विवस्वते नमः। गुल्फयोः प्रभाकराय नमः। सर्वाङ्गे सहस्रांशवे नमः। दिग्विदिक्षु भगाय नमः। बाह्ये तमोघनंसाय नमः। अभ्यन्तरे भगाय नमः। ध्यानम्। भास्वदरत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम्। एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या ग्रहाणार्घ्यं दिवाकर। मन्त्रम्। ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः। अग्निमीले नमस्तुभ्यं ईशत्तूर्यस्वरूपिणे
अज्ञाया हि वीतये त्वं नमस्ते ज्योतिषां सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। अथ श्री सूर्यमंडल स्तोत्र। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरंचि नारायण शंकरात्मने नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामशुसम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्याद्दिह मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। अथ श्री सूर्य कवच।
श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्यो व्यान्नयनद्वन्द्वम् आदित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यम् अरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्तत् सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्री सूर्य देवार्पणमस्तु। आदित्य हृदय स्तोत्र। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। सूर्यस्य द्वादश नाम नमस्कारम्। ओम आदित्याय नमः, ओम दिवाकराय नमः, ओम भास्कराय नमः, ओम प्रभाकराय नमः, ओम सहस्रांशवे नमः, ओम त्रिलोचनाय नमः, ओम हरिदस्वाय नमः, ओम विभावसवे नमः, ओम दिनकराय नमः,
ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्रीकृष्ण ऋषिः अनुष्टोप श्री सूर्यनारायणो देवता हरितहय रथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मंत्रः मम सर्वरोग निवारणाय श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं करणयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाहुवोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वर्घमणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कंठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाहुवोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकराय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नोः गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वांगे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघनंसाय नमः अभ्यन्तरे भगाय नमः ध्यानम् भास्वदरत्नाढ्यमौलिः स्फुरदधर रुचारञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अर्घ्यम् एहि सूर्य सहस्रांशो तेजो राशिः जगत्पते अनुकंपय मां भक्त्या ग्रहाणार्घ्यं दिवाकर मंत्रम् ओम घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशत्तूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः
आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। अथ श्री सूर्यमंडल स्तोत्र। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूति स्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शंकरात्मने। नमोस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसंभवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसंख्यायुगधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं देवगणैः सुपूजितं विप्रैः स्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्याद्दिह मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विश्वसृजं प्रसिद्धं उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। अथ श्री सूर्यकवचम्। श्रीसूर्य उवाच साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवत् पठनाद्धारणाद् विष्णुः
सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम् सूर्योऽव्यान्नयनद्वन्द्वम् आदित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठेन्नित्यम् अरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्तत्सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्री सूर्य देवार्पणमस्तु।